पुनन्दमनवोधिया पुनन्द विश्व आजवः जातवेदः पवित्रवतो पवित्रेण पुनाहिमः शुक्रेण देवदेजदोऽग्ने कृत्वा कृतोकं ऋणो गत्ते पवित्रमर्चुषीयज्ञे विततमन्थरा ब्रह्मतेन पुनीमहे उभाभ्याम् देवसवितः पवित्रेण सवेन च इदम् ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागादो यस्यै भक्वे स्तुनवो वितपृष्ठाः तजामदन्तस्वधमाध्येषु भजग्स्याम् प्रयोर्जीनाम् वैश्वणोरस्महिर्मापुनादो पादप्राणेने श्रुरोमजो भूः जावा पृथिवीपगसापजोभिः अर्तावरी हिण्ये मापनीताम् बृहद्भिः सविदस्त्रुभिः वरधिष्ठैर्देवमन्वभेयज्ञेदक्षैः पुनाहिमा केन देवा पुनता एनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे यः पावमानी रध्येदीर्षभिः सम्भृतकम् रसो सर्वकम् सपूतमश्नादि स्वरितम् मातरिश्वना पावमानीर्यो अध्येदीर्षभिः सम्भृतकम् रसम् तस्मै सरस्वतिः क्षीरकम् सत्पिर्मथोदकम् पावमाने स्वस्यैने सदुगाहिपयस्वते हर्षभिः सम्भृतोरसः ब्राह्मणे स्मृतकम् हितम् पावमानीर्तिशन्तुनः इमम् लोकमथो कामाम् समर्थयन्तुनः देवीर्देवे समावृताः पावमाने स्पश्यनेः सुदुघाहिघृतश्रुतः हर्षभिः सम्भृतोरसः ब्राह्मणे स्मृतकम् हितम् येन देवाः पवित्रेण आत्मानम् वनते सदा तेन सहस्रधारेण पावमान्यप्पनन्दमा प्राजापत्यम् पवित्रो यतोऽद्यामकम् हिरण्मयम् तेन ब्रह्मविदो भजम् भूतम् ब्रह्म पुनीमहेन्द्र सुनिधि सहमाप्नादो सोमस्पश्चावरुणः समेत्या
यमो राजा प्रमुनाभिप्रणवहवेदामोर्जगञ्जा पुनातो भूर्भुवस्सुवः तत्संजो रावणीमहे गातुं यज्ञाया गातुं यज्ञपतये देवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगादभेदं सन्नो असुधुपदे सञ्जुदुष्पदे ॐ शान्तिः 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 प्रतिजाने कस्मान् स्वावेशो नमिव भवानः यत्त्वेमहे तन्नो प्रसन्नयद्वसन्तुष्पदे वास्तो प्रजक्मजा सकमसादक्षमिनमजाकातपत्या भाक्यमुदो केवरुन्नो रुदम्बादस्वस्तिभिस्तानः नीवः वास्तोऽस्पदे विश्वारूपान्या विष्णुसखा सुदेवकेथिनः शुभगं शुभं शुचकं शुचिः इन्द्रात्मेभ्यः ओम इंद्राग्नेभ्यामिति इंद्राग्नेभ्यां त्वा आसगज सागजा आगजा झज्मे आघाराभ्यां च आघाराभ्यां धृतसा वट्टसा उक्थेभिः स्तोमेभिः छन्दोभिर्दिछन्दः भीरये वोषाजातानां मध्यमस्थाय मध्यमस्थे यायेत मध्यमास्थे अयामया त्वा सागुजा आगुजा झमति अम्बा तुला सत्नन्दे सत्नहे अभ्रयन्ते मेघयन्ते वर्षयन्ते सुवर्णिका नामासि प्रजापतनद प्रजापतना त्वा विश्वाभिः देविः उपेति तथा मे पृथिवी उदपुरयुत्सुदापुरं मन्यनाविष्टा मनुष्याः ते गोप्तारः अग्निर्यत्तैर्यत्तः स्याम् ताम् अहं प्रेति भजे सा मे धर्मा च वर्मा चास्तु अधिज्योतिथिज्योः अन्तरिक्षं ब्रह्मणा विष्टामृतः ते गोप्तारः वायुः व्यत्तैर्यत्तः स्याम् तामहं प्रेति भजे सा मे धर्मा च वर्मा चास्तोजोः अपराजिते च पराजिता अमृतेनाविष्टा चाहते गोप्तारः सूर्यः व्यत्तैर्यत्तः स्याम् तामहं प्रेति भजे सा मे धर्मा च वर्मा चास्तु बृहस्पतिः त्वा आहरतो पृथिव्याः पृष्ठे दुष्पदे मुस्मे प्राणाय प्राणाजा पानाय च पानाजा विश्वं ज्योतिः च अग्निः ते अधिपतिरित्यधिपतिः विश्वकर्मेति विश्वाकर्मा त्वा आसादयतु अन्तरिक्षस्य पृष्ठे दुष्पदे मुस्मे प्राणाय प्राणाजा पानाय च पानाजा विश्वं ज्योतिः च वायुः ते अधिपतिरित्यधिपतिः प्रजापतिरिति प्रजापतिः त्वा आहरतो दिवः पृष्ठे चतुष्पदे मुस्मे प्राणाय प्राणाजा पानाय च पानाजा विश्वं च परमेष्ठी ते अधिपतिरित्यधिपतिः पुरोवातसनृति पुरोवातासनिः असि अभ्रसनृत्यभ्रासनिः असि विजुसनृति विद्युतसनिः असि स्तनयत्नुसनृति स्तनयत्नुसनृति स्तनयत्नुसनिः असि पुष्टिसनृति पुष्टिसनिः असि यज्ञेः यानि असि
देवानां मड्ने जाने चग्ने जाने असि वाजो जाने असि देवानां वाजो जाने वाजो जाने असि अंतरिक्षस्थाने असि देवानां अंतरिक्षजाने चंतरिक्षाजाने असि अंतरिक्षं त्वा आसृराजा त्वा आसृणिकाजा त्वा अतिकाय दिशातिकाजा त्वा आकेताजा त्वा आप्रेतसहिते प्राचेतसे त्वा आविवस्वते त्वा आदिवः त्वा आजुषे आदित्येभ्यः त्वा आर्चे त्वा आरुचे त्वा आजुते त्वा आभासे त्वा ज्योतिषे त्वा आयशोदामिति यशहादां त्वा आयशसि तेजोदामिति तेजहादां त्वा तेजसि वयोदामिति वयहादां त्वा आपयसि वक्षोदामिति वक्षहादां त्वा आवर्तसे द्रविणोदामिति द्रविणहादां त्वा आद्रविणे धातुजामि तेनार्षणा तेना ब्रह्मणा तया देवतजाङ्गरसितो ध्रुवासिता भूयस्कृत भूयः कृतो असि वरिवस्कृत वरिवः कृतो असि प्राची असि ऊर्ध्वा असि अन्तरिक्षसत्यन्तरिक्षासतो असि अंतरिक्षे सीताप्सुहृदत्यप्सुहृदो असि सेनासतो असि क्रुद्धसति क्रुद्धासतो असि सुपर्णसतति सुपर्णासतो असि नागसति नागासतो असि पृथिव्याः त्वा आद्रविणे साधयामि अंतरिक्षस्या त्वा आद्रविणे साधयामि दिवः त्वा आद्रविणे साधयामि दिशां त्वा आद्रविणे साधयामि त्रिभुवनादामिति द्रविणहादां त्वा आद्रविणे साधयामि पाणमिति प्राणं हे पाहि अपानमिति पानं हे पाहि व्यानमिति वीयनं हे पाहि आयुहो मे पाहि विश्वाजुरति विश्वा आयुहो मे पाहि सर्वाजुरति सर्वा आयुहो मे पाहि अग्ने तूते परमं हृतो नामा तौ एति हि समितिरभावहि पाञ्चजन्येषु दिपाञ्चाजन्येषु अपीति यदि अग्ने जवाः एवाः ऊमाः सप्तः सकरः सुमेघ इति सुमेघः अग्निना विश्वासाड् सूर्येणा स्वराडति स्वाराड् कृत्वा आह देवते ऋषभेणा तुष्टा आजनेना मघवानति मघा भानो दक्षिणजा सुवर्ग इति सुवाहागः मन्युना प्रहेतरुत्राः सौहा आर्जेना तनूधा इति तनूधाः अन्येनागयः पृथिव्याः असुनोतो अर्घ्युच्च कोभिः अन्नादैश्चन्नादः वृषत्कारेण वृषटोकारेण रुद्धः साम्ना तनूपा इति तनूपाः विराजति विराजा ज्योतिष्मान् ब्रह्मणा सोमपाविति सोमापा गोभिः यं दधारा क्षत्रेण मनुष्याणो स्वेनाचार्थेना च वज्रीयतुभिरित्यर्तुभिः प्रभुरति प्राभुः संवत्सरेणिति संवत्सरेण परिभूरति परिभूः तपसाना अनाधृष्ट इत्यनाधृष्टः सूर्यः सन्नुतनोभिः प्रजापतिरति प्रजापतिः मनसान्धः छेदगिच्छागितः धाता दीक्षायां सुविता भृत्यां पुरुषा सोमक्रियण्यामिति सोमाक्रियण्यां वरुणः उपनद्धैत्युपानद्धः असुरः यजमानः मित्रः कृतः शिविविष्ट इति शिविविष्टः आसादितैत्यासादितः नरन्धिषः प्रोच्यमान इति प्राभुक्ष्यमानः अधिपतिरित्यधिपतिः आगत इत्यागतः प्रजापतिरिति प्रजापतिः प्रणीयमान इति प्राणीयमानः अग्निः आग्नेयध्रैत्याग्निध्रे बृहस्पतिः आग्नेयध्रादित्याग्निध्रातु प्रणीयमान इति प्राणीयमानः इन्द्रः हविर्धान इति हविर्धाने दितिः आसादितैत्यासादितः विष्णुः वावक्रियमान इत्युपावक्रियमानः अथर्वा उपोत इत्युपावुत्तः जमः अभिषूत इत्यभिषूतः अभिषुत इत्यभिषुतः पूतपा इत्यपूतापाः अभिषुत इत्यभिषुतः अपूतपा इत्यपूतापाः अधुजमान इत्याधुजमान आधुजमान इत्याधुजमान वायुः भुजमानः मित्रः केशविदीक्षिराशिः मन्त्रे श्रीः वैश्वदेव ऐश्वादेवः उन्नीरयितुतो हितः रुद्रः आहुत इत्याहुतः वायुः आवृत्त इत्यावृत्तः रुदक्षा इति रुदक्षाः प्रतीक्षाद इति प्रतीक्षातः भक्षः आगत इत्यागतः पितॄणां नाराजकञ्जः शुः आत्तः बन्धुः अवभृतमित्यवाभृतम् अवप्रयन्नित्यवाप्रयन् समुद्रः अवगत इत्यवागतः सलिलः प्रप्लुतैप्लाप्लुतः शुभः उदृशमित्यदुर्जं गतः पुत्रिकाः नक्षत्रम् अग्निः देवता अग्नेर्चः स्थापजापतिर्ति प्रजापतेः धातुः सोमस्यार्चे त्वा रुचे त्वा आजुते त्वा आभासे त्वा आजुषे त्वा आरोहिणी नक्षत्रम् प्रजापतिर्ति प्रजापतिः देवता मृगशीर्षं मृगाशीर्षं नक्षत्रं सोमः देवता आर्द्रा नक्षत्रं रुद्रः देवता पुनर्वसु इति पुनः वसु नक्षत्रम् अदितिः देवता आतिष्यः नक्षत्रं बृहस्पतिः देवता आश्लेषा इत्या आश्लेषाः नक्षत्रं सर्पाः देवता
मघाः नक्षत्रं पितरः देवता फल्गुणी इति नक्षत्रं ऋजमा देवता फल्गुणी इति नक्षत्रं भगः देवता हस्तः नक्षत्रं विविता देवता चित्रा नक्षत्रं रः देवता स्वाति नक्षत्रं वायुः देवता शाखे इति विशाखे नक्षत्रं इन्द्राग्नीति इन्द्रा अग्नि देवता अनुराधा इत्यनुराधाः नक्षत्रं मित्रः देवता रोहिणी नक्षत्रम् इन्द्रः देवता विसुता विधिविसृतो नक्षत्रं पितरः देवता आषाढाः नक्षत्रम् आपः देवता आषाढाः नक्षत्रं विश्वे देवाः देवता श्रोणा नक्षत्रं विष्णुः देवता श्रविष्ठाः नक्षत्रं वसवः देवता सदभिष इति शताभिषको नक्षत्रम् इन्द्रः देवता प्रोष्पदा इति प्रोष्ठपदा इति प्रोष्ठपदा नक्षत्रं मजः एकपादित्येका पातु देवता प्रोष्ठपदा इति प्रोष्ठपदाः नक्षत्रं महीः बुद्ध्या देवता रेवती नक्षत्रं पूषा देवता स्विगजावित्यस्वाविधौ नक्षत्रम् अश्विनौ देवता अपभरणीत्यपाभरणी नक्षत्रं यमः देवता पूर्णा पश्चादुदुधे देवाः अततुः मधुः च माधवः च वासन्तिकोऽर्तो इति शुक्रः च शुचिः च ग्रैष्मोऽर्तो इति नभः च नभस्यः च वार्षिकोऽर्तो इति ईशः च ऊर्जः च शारदो अर्तो इति सहः च सहस्यः च हैमन्तिकोऽर्तो इति तपः च तपस्यः च शैशिरो अर्तो इति यज्ञेः अन्तश्लेष इत्यन्तः श्लेषः श्रीकल्पेतां जावा पृथिवी दिज्जावा पृथिवी कल्पन्ता आपः ओषधीः कल्पन्तामग्नजः पृथको मम ज्येष्ठ्याया संवृता इति सा वृताः ये अग्नजः समनस इति सा मनसः अन्तरा जावा पृथिवी दिज्जावा पृथिवी शैशिरो अर्तो इति अभीति कल्पमानाः इन्द्रौ शिवा देवाः अभि समिति विशन्तो संयतो चापचेता इति प्राचेताः च अग्नेः सोमस्य सूर्यस्य उग्रः च भीमा च तृणां यमस्य इन्द्रस्य ध्रुवा च पृथिवी च देवस्य सुवितुः मरुतां वरुणस्य धरित्री च मित्रावर्णयोरतिमित्रावर्णयोः मित्रस्य धातुः प्राची च प्रतीची च वसूनां रुद्राणाम् आदित्यानां ते अधिपते च धीमतजः तेभ्यः नमः ते नः मृडयन्तु ते यं दिष्मः यः च नः ज्येष्ठितं वः जम्भे दधामि सहस्रस्य प्रमेति प्रामा असि सहस्रस्य प्रतिमेति प्रतिमा असि सहस्रस्य विमेति भीमा असि सहस्रस्य उन्मेजुदोमा असि सहस्रः असि सहस्राया त्वा इमाः मे अग्नेष्टकाः धेनवः सन्तु एका च शतं च सहस्रं च आयुतं च नियुतमिति नियुतं च प्रयुतमिति प्रायुतं च अर्बुदं च यर्बुदमिति मेद्बुदं च समुद्रः च मध्यं च अन्तः च परार्ध इति परार्धः च इमाः इष्टकाः धेनवः सन्तु षष्टिः सहस्रं नगितं नक्षीयमानाः तुस्था इत्युता स्थाः कृता वृथ इत्युता वृथः कृतस्युत इति कृताश्रुतः मधुश्रुत इति मधोश्रुतः ऊर्जस्वतेः स्वधा विनिर्ति स्वधा विनिहिताः मे अग्ने इष्टकाः धेनवः सन्तो विराज इति विराजः नाम अमदुघा इति कामादुघाः अमुत्रा अमुष्मिन्नो लोके समिदिति संयुतो दिशामाशया नः सुवर्वजिति सुवहावितो मधोः अतः माधवः पातु अस्मान् अग्निः देवः दुष्टरीतुहोताभ्यः इदं क्षत्रं रक्षतु पातु अस्मान् रथन्तरमिदर्थं थरं सामभिर्दिशामाभिः पातु अस्मान् गायत्री संसां विश्वरूपेति विश्वारूपा त्रिवृतो नः विष्टयेति वेस्तजा स्तोमहान्नवात योजः दिशां निभूतिरित्यभिः भूतिः दोधायिति वजः धाहसिः सूत्रे अहने ओजुषीनाम्राहवितिरित्यधीपतिः ब्रुतातो तः नामहि क्षत्रं विस्मतः धारजा इदं रहतो सामा क्षत्रभजति क्षत्रावृतो वृद्धविष्णुयमिति वृद्धा विष्णुहं दृष्टुभा ओजः सुहितं उग्रवीरयच्छुद्रावीरम् इन्द्रास्तोभे रामचुसेरति पञ्चादशेना मध्यं इदं वातेनाथकरेण रक्षा प्राची दिशां सहयशा इति सहायशः यशस्पति विश्वे देवाः पापुषा अह्नां सवर्वतीति सुवहावति इदं क्षत्रं दुष्टरम् अस्तोजः अनाथष्टमित्यनाथष्टं भाष्यं सहस्रतो विरूपे सामन्नो विहाततोषके मातगच्छ एनो भिक्षो एति वेषजामः विश्वे देवाः पुरुषेण सप्तादशेनावर्षः इदं क्षत्रं श्रीलबालमिति सुदाभातमुग्रं भर्तृ सत्यां क्षत्रम् इदं दधान
अस्तेत्युपास्था आशानं मित्रवदति मित्रावतो अस्तु ओजः मित्रावरुणेति मित्रावरुणः आशरदान्नां चिकित्रो इति अस्मे राष्ट्रायामहि सर्वागच्छतं वैराजे सामन्नो अधीति मे एव निशानुष्टुभे च नोऽस्तु भा सम्भृतमिति साम्भृतं वीर्यं सहा इदं क्षत्रं मित्रवदिति मित्रावतो आर्तदानित्यार्द्राधानो मित्रावरुणेति मित्रावरुण आरक्षतम् आधिपत्येरित्याधिपत्यैः सम्राडति शाम् सहसाम्निति सहसाम्ने सहस्पतिर्तुः हेमन्तः विष्ठयेति वीस्तजा नः भूर्तोऽवस्युवाता इत्यवस्यो भातः वहतिः नो शक्वरेः इमं यज्ञं हन्तो नः कृताचिः सुवर्भतीति सुवहाभते सुदुघेति सोदुघा नः पयस्पति शां देवी अवतो नः कृताचिः त्वं गोपा इति गोपाः पुर एति पुरः एता उता पश्चात् बृहस्पते जाम्यां वाचम् ऊर्ध्वा दिशां हन्ति हि आशा ओषधीनां संवत्सरेणिति संवत्सरेणा सविता अह्नां रेवतो सोमा अचिछन्दा इच्छति छन्दाः वो छन्दः जातः शत्रुडिच्च जाता शत्रुः शोनानः स्तोमत्रयस्त्रिकुंशैति स्तोमात्रयस्त्रिकुंशे भुवनश्चापत्नी वस्पद्वादिति वस्तोवादिः अभीति नः गुणा हे कृतवदिति कृतावति सवितः अधिपत्येरित्याधिपत्यैः बृहस्पतिः रन्तिः आशा नः अस्तो ध्रुवा अशां विष्णुपत्नीति विष्णुपत्नी अघोरा अस्या ईशाना सहसहाजा मनोता बहपतिः उतरश्वा उता वाजुः सन्धुवाना इति सन्धुवानाः वाताः अभीतिनः कृणन्तो विष्टम्भैति स्तम्भः दिवः धरणः पृथिव्याः अस्या ईशाना जगतः विष्णुपत्नीति विष्णुपत्नी विश्वविजायति विश्वावजाः यशयन्ति शुभोदृतिशो भूतिः शिवानः सुतो अजितिः उपस्थयित्युपास्थे वैश्वानरः नः ऊच्या पृष्टः दिवि अन्विति नः आद्या अनवतरिच्च नो मतिः अन्विति हेतो नमतरिच्च नो मते त्वं खया नः चित्रः एति भवतो कः आद्या शुन्ते नमः ते रुद्रामण्डवे उतो इति ते शवे नमः नमः ते अस्तो धन्वने बाहुभ्यामिति बाहुभ्यां ताते नमः जाते एषु शिवतमेति शिवातमा शिवं बभूवाते धनुः शिवा सर्वजा तवातजा नः मुक्ता मुटजा जाते रुद्रा शिवातनोः अघोरा पापकाशनीति पापाकाशनी रुजा नः तनुवा सन्तमेति सन्तमया गिरीशं तेति गिरीशन्ता अभीति चाकसिः जामिषं गिरीशन्ति गिरीशन्ता हस्ते दुहर्षिस्तवे शिवां हृद्रति गिरित्रातां कुरु माहि पुंसिः पुरुषं जगतो शुभेनावति सा त्वा गिरिशाच्छा वदांसि यथा नः सर्वं यतो जगतो यक्ष्मं सुमना इति सुमनाः असतो अथेति अवोषितो अधिवक्ते च धीवक्ता प्रथमः दैजः विषगो अहेनो चा सर्वानो जम्भयनो सर्वाः चादुधान्य इति आदुधान्यः असूयः ताम्रः अरुणः उता बृहो सुमङ्गल इति सुमङ्गलः धान्य इति आदुधान्यः असूयः ताम्रः अरुणः उता बभ्रुः सुमङ्गल इति सुमङ्गलः ये चा इमां रुद्राः अभितः दिक्षु शताः सहस्रशैलिसहस्राः वेति येषां येरः धीमहे असौ यः अवसर्पते च वा सर्पते नीलग्रीवेति नीलाग्रीवः विलोहितेति विलोहितः उता एनं गोपा इति गोपाः अदृशन्नो दहार्य इच्छुदाहार्यः उता एनं विश्वा भूतानि सह दृष्टः मुनयाति नः नमः अस्तु नीलग्रीवायति नीलाग्रीवाय सहस्राक्षायामीरिषे यथो इति ये अस्या सत्त्वानः अहं तेभ्यः करो नमः प्रेति मुञ्चा धन्वनः त्वम् उभयोः आर्त्मयोः ज्याम्याः चाते हस्ते ईशवः परेति ताः भगव इति भगावः भपा अवच्चेत् वादच्चाथनुः त्वं सहस्राक्षे सहस्राक्षा सर्वेषु दैवसुताक्षु निशीर्यति निशीर्या कल्याणां मुखा शिवः नः सुमना इति सुमनाः भवावेज्यमिति वेज्यं धनुः कवर्दिनः विशल्य इति विशल्यः बाणवानिति बाणाबाणो भूता अनेशन्नो अस्यायशवः आभो अस्यानिषङ्गतिः याते हेतिः मिहिष्टमिति मिडुः तमाहस्ते बभूवाते धनुः
तया अस्मान् विश्वतः त्वं लक्ष्मजा परेति भुजा नमः ते अस्तु आदुर्द आगुधाजानाथ ताजे चनाथ ताजाधुष्णवे उभाभ्याम् भूताथे नमः बाहोभ्याभित बाहोभ्यां तवा धन्वने परीति ते धन्वना तेति अस्मान् हुनतो विस्मृतः थो इति यः यशोधिरिति शोधिः तवा आरे अस्मतो नीति धेताम् नमः हिरण्यबाहवे हिरण्याबाहवे सेनान्येति सेनान्ये दिशाञ्च पतजे नमः नमः वृक्षेभ्यः हरिकेशेभ्यः हरिकेशेभ्यः पशूनां पतजे नमः नमः स्पन्दराज ऋषिमते ऋषीमतेऽवधीनां पतजे नमः नमः पुरुषाजा व्याधनेति व्याधने अन्नानां पतजे नमः नमः हरिकेशाय हरिकेशाय उपवेतन इत्युपवेतने पुष्टानां पतजे नमः नमः भवस्याहेच्च जगतां पतजे नमः नमः रुद्राय तदाविन इत्या तदाविने क्षेत्राणां पतजे नमः नमः भूताय हन्ताय वनानां पतजे नमः नमः रोहिताय स्थवतजे वृक्षाणां पतजे नमः नमः मन्त्रणे वाणजाय क्षाणां पतजे नमः नमः भुवन्तजे वारवस्कृताय यदि वारिवः कृताय वसतीनां पतजे नमः नमः चेर्घोषाये शुचिः घोषाय आक्रन्दयते वत्तीनां पतजे नमः नमः कृत्स्नभीताय कृत्स्नाभीताय धावते हत्वनां पतजे नमः ओम नमः सहमानाय व्याधनैतने व्याधने आव्याधनीनामिच्च आव्याधनीनां पतजे नमः नमः कुभाजा निषङ्गणैतने सङ्गणे तेनानां पतजे नमः नमः निषङ्गणैतने सङ्गणे यशोधीमत इति यशोधीमते दुष्कराणां पतजे नमः नमः वञ्चते परिवञ्चते इति परिवञ्चते अजूनां पतजे नमः नमः निचेरवैतने चेरहे परिधरागेति परिधराजारण्यानां पतजे नमः नमः सुकाविद्भैति श्रुकाविभ्यः विघागं सद्भैदिघागं सतोभ्यः मुष्णतां पतजे नमः नमः सिमद्भैत्यसिमतोभ्यः नक्तं जरद्भैजरदोभ्यः विकृन्तानां विप्राकृन्तानां पतजे नमः नमः उष्णेषणे गिरिधरायेति गिरिधराजाकुलुञ्जानां पतजे नमः नमः सिमद्भैति सुमतोभ्यः धन्वाविद्भैति धन्वाविभ्यः च वः नमः चाभः नमः नमः आतन्वानेभ्यः च आतन्वानेभ्यः प्रतिदधानेभ्यः प्रतिदधानेभ्यः चाभः नमः नमः आगच्छद्भैश्चागच्छदोभ्यः विषयद्भैर्विषयतोभ्यः चाभः नमः नमः अस्यद्भैश्चस्यतोभ्यः विद्यद्भैर्विद्यतोभ्यः चाभः नमः नमः आसीनेभ्यः शयानेभ्यः चाभः नमः नमः स्वपद्भैर्स्वपतोभ्यः जाग्रद्भैर्जाग्रतोभ्यः चाभः नमः नमः तिष्ठद्भैर्तिष्ठतोभ्यः धावद्भैर्धावतोभ्यः चाभः नमः नमः सभाभ्यः सभापतिभ्यः चाभः नमः नमः अश्वेभ्यः अश्वपतिभ्यः चाभः नमः नमः आव्याधिनीभ्यः विध्यन्तीभ्यः चाभः नमः नमः उग्राणेभ्यः मुगणाभ्यः त्रिगुंहतेभ्यः चाभः नमः नमः कृत्सेभ्यः कृत्सपतिभ्येति कृत्सपतेभ्यः चाभः नमः नमः वादेभ्यः वादपतिभ्यः चाभः नमः नमः गणेभ्यः गणपतिभ्येति गणपतिभ्यः चाभः नमः नमः विरूपेभ्यैति विरूपेभ्यः विश्वरूपेभ्यैति विश्वारूपेभ्यः चाभः नमः नमः महद्भ्यैति महतोभ्यः क्षुल्लकेभ्यः चाभः नमः नमः रथेभ्यैति रथेभ्यः चाभः नमः नमः रथेभ्यः रथपतिभ्यः चाभः नमः नमः सेनाभ्यः सेनानेभ्यैति सेनानीभ्यः चाभः नमः नमः क्षत्रुभ्यैति क्षत्रोभ्यः संग्रहेतृभ्यैति संग्रहेतृभ्यः चाभः नमः नमः तक्षभ्यैति तक्षाभ्यः रथकारेभ्यैति रथाकारेभ्यः चावः नमः नमः कुलालेभ्यः कर्मारेभ्यः चावः नमः नमः पुञ्जिष्टेभ्यः निषादेभ्यः चावः नमः नमः यशुकृद्भैति यशुकृतोभ्यः धन्वगद्भैति धन्वगतोभ्यः चावः नमः नमः मुखजभ्यैति मुखजोभ्यः स्वनेभ्यैति स्वनेभ्यः चावः नमः नमः स्वभ्यैति स्वाभ्यः स्वपतिभ्यैति स्वपतिभ्यः चावः नमः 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 भवाय च रुद्राय च नमः सर्वाय च भूतये च नमः नीलग्रीवाय नीलाग्रीवाय च श्रुतिकण्ठ
दिगंठागे दिगंठाजा च नमः कवर्धने च व्युक्तकेशागे दिव्युक्ताकेशाजा च नमः सहस्राक्षाय सहस्राक्षाजा च रजसन्वने सतासन्वने च नमः गिरिशाजा च शिविष्टाय शिविष्टाजा च नमः मेढुष्टमागे मेढोतमाजा च इषुमतैति सोमते च नमः ह्रस्वाजा च वामनाजा च नमः भते च वर्षीयसे च नमः वृद्धाया च संवृध्वनैति संवृध्वने च नमः अग्रजाजा च प्रथमाजा च नमः आशवे च जराजा च नमः शीघ्रियाया च शीभ्याया च नमः ऊर्म्याया च वस्वन्याये च वास्वन्याया च नमः ह्रोदस्याया च द्वीप्याया च नमः ज्येष्ठाया च कनिष्ठाया च नमः पूर्वजाय च पूर्वाजाया च परजाये च पराजाया च नमः मध्यमाया च अपकल्भाये च पाकल्भाया च नमः जघन्याया च बुद्ध्याया च नमः शोभ्याया च वृषर्याय प्रतिशर्याया च याम्याया च क्षेम्याया च नमः ऊर्वर्याया च खल्याया च नमः श्लोक्याया च वसान्याये च वासान्याया च नमः वण्याया च हक्ष्याया च नमः श्रवाया च प्रतिश्रवाय प्रतिश्रवाया च नमः आशुसेनाये चाशुसेनाया च आसुरथाये चासुरथाया च नमः शूराया च उभिनुते च वाभिनुते च नमः वर्मिणे च वरोधिने च नमः बिल्मिने च कवचने च नमः सुताया च सुतसेनाय सुतासेनाया च नमः दुन्दुभ्याया च हरण्याये च हरण्याया च नमः विष्णवे च मुषागे प्रामुषाया च नमः दूताया च प्रहिताय प्राहिताया च नमः विसङ्गणैति संगणे च विषुधमदैति सुधीमते च विषुधमदैति सुधमते च नमः तीक्ष्णेशवागिति तीक्ष्णाय च आयुधने च नमः स्वायुधागति सु आयुधाया च सुधन्वनैति सुधन्वने च नमः श्रुत्याया च पथ्याया च नमः काट्याया च नीत्याया च नमः सूद्याया च सरस्याया च नमः नाद्याया च वैशन्ताया च नमः कोप्याया च वट्याया च नमः वर्ष्याया च वर्ष्याया च नमः मेघ्याया च वर्षिष्याया च मेघ्याया च विद्युत्यागिति विद्युत्याया च नमः ईध्रियाया च आदप्याये च आदप्याया च नमः वात्याया च रेष्म्याया च नमः वास्तव्याया च वास्तुपागिति वास्तुपाया च वास्तुपागिति वास्तुपाया च नमः सोपाया च रुद्राया च नमः ताम्राया च अरुणाया च नमः शङ्गाया च भूतैते च नमः उग्राया च भीमाया च नमः ग्रेवधाये च ग्रेवधाया च दूरेवधाय च दूरेवधाया च नमः हन्त्रे च हनीसे च नमः वृक्षेभ्यः हरिकेशेभ्यः हरिकेशेभ्यः नमः ताराया च नमः शम्भवगिति शम्भवे च मयो भवैति मजः भवे च नमः शङ्करागिति शङ्कराया च मयस्करागिति मजः कराया च नमः शिवाया च शवतरागिति शिवाथराया च नमः तीर्थ्याया च कूल्याया च नमः वार्याया च वार्याया च नमः प्रतरनागिति प्रातरणाया च उत्तरनाये च उत्तरनाया च नमः आधार्यायेत्या आधार्याया च आलाद्यायेत्या आलाद्याया च नमः सच्प्याया च फेन्याया च नमः सिगत्याया च प्रवाह्यायेति प्रावाह्याया च नमः ईरण्याया च प्रपथ्यायेति प्रापथ्याया च नमः कुंशिलाया च क्षयनाया च नमः कवर्धने च पुलस्तजे च नमः गोष्ठ्यायेति गोष्ठ्याया च दुह्याया च नमः दल्प्याया च गेह्याया च नमः काट्याया च क्वरेष्ठायेति क्वरेस्थाया च नमः हृदय्याया च निवेश्यायेति निवेश्याया च नमः पाकं संज्ञाया च रजस्याया च नमः शुष्क्याया च हरित्याया च नमः लोप्याया च वलप्याया च नमः ऊर्व्याया च शूर्म्याया च नमः पर्ण्याया च वर्णसद्यायेति वर्णसद्याया च नमः अपकुरमाणाये च पाकुरमाणाया च भिघ्नते च भिघ्नते च नमः आक्षते च आक्षते च वृक्षते प्राक्षते च नमः महाग्रिकेभ्यः देवानां हृदयेभ्यः नमः विक्षीणकेभ्यैति वीक्षीणकेभ्यः नमः विशन्वत्केभ्यैति विशन्वत्केभ्यः नमः आणिरोहतेभ्यैत्यानेहतेभ्यः नमः आमीवत्केभ्यैत्या आमीवत्केभ्यः नाभेदसहापथेदरतोणिरलोहितेति नीलालोहिता येषां वृषाणामेषां सूनां मा भे मा नहामो इति येषां किं क्षणा अममतो
आममतु जाते रुद्रा शिवा तनो शिवा विश्वाः भेटति विश्वाः भेटति शिवा रुद्रश्चा भेटति यानः मृगाजीवसे यमां त्लयातमसे एकपद्ने क्षयद्विरागेति क्षयतोभिराजा प्रेति भ्रामहे मतिं यथा नः शम्मसतो द्विपदे इति द्विपदे चतुष्पदे चतुःपदे विश्वं पुष्टं ग्रामे अस्मिन्नो नातुरमित्यनातुरं मुडानः रुद्रावतानः मयः कृधे क्षयद्विरागेति क्षयतोभिराजा नमसा विधेमाते यतोषं च योः च पुनः आगजयिच्चा आगजे पिता ततो श्यामातमा रुद्रापणी दाविदप्राणितो मानः महान्तं उतामानः भाकं मानः उक्षन्तं उतामानः उक्षितं मानावदे पितरं मा उता मातरं प्रजाः मानः तनुवः रुद्रारिषः मानः तोकेतनजे मानः आगिषीमानः गोषो मानः स्वेषो रीर्षः विरानमानः रुद्राभामितः भामितः विधेः हविष्मन्धान्वसा विधे माते आरातुते गोघ्नेति गोघ्ने उता पुरुषघ्नेति पुरुषाघ्ने क्षयद्वीरायेति क्षयतोभिराजासं नम् अस्मेति ते असतो रक्षा च नः अधीति च देवा ब्रूहि यथा च नः शर्मा चाद्विपुरः इति द्विपुरः स्तुहि उतं गर्तसदमिति कर्तासं युवानं मृगं नाभीमं पहत्नं मुग्रं मुडाजरित्रे प्रास्तपानः अन्यं ते अस्मतो नीति वपन्तो सेनाः परीति नः रुद्रस्याहेतिः वृणक्तोपरीति त्वेषस्य दुर्मतिरिति दोमतिः अघायोरित्यघायोः अवेति स्थिरा मघवद्भ्यगिति मघवतोभ्यः तनुष्वामीढ्वः तोकायातनयाजा मुडजा मीढुष्टमेति मीढुः तमाशिवतमेति शिवा तमाशिवः नः शमनागिति सोमनाः भवा परमे वृक्षे आगितं विधायेति निधायाकृतिं वसानः एति छदापिनाकं भ्रतो एति गहि विकीर्ते दिवि कीर्ता विलोहिते दिवि लोहिता नमः ते अस्तो भगवगिति भगामहायाः ते सहस्रं हेतजः अन्यम् अस्मतो नीति वपन्तोताः सहस्राणि सहस्रधेति सहस्राधा बाहुवो तवा हेतजः तासाम् ईशानः भगवगिति भगामहा प्राचीना मुखा आकृति सहस्राणि सहस्रैति सहस्राजः ये रुद्राधीति भूम्यां तेषां सहस्रयोजन इति सहस्रायोजने वेति धन्वानि धन्वसि अस्मिन् महति अर्णवे अन्तरिक्षे भवादि नीलग्रीवागिति नीलाग्रीवाः शितिकण्ठागिति शितिकण्ठाः शर्वाः अधः क्षमाचराः नीलग्रीवागिति नीलाग्रीवाः त्रिकण्ठागिति शितिकण्ठाः दिवं रुद्राः उपश्रितागित्युपाश्रिताः ये वृक्षेषु हस्पिञ्जराः नीलग्रीवागिति नीलाग्रीवाः विलोहितागिति विलोहिताः ये भूतानां धिपतयेच्युधीपतयः शिखासैति विशिखासः कपर्दिनः ये अन्येषु विविध्यन्तीति विविध्यन्ति पात्रे शोल्पतः जनानो ये पथां पथरक्ष इति पथिरक्षजः ऐलभृताः यव्युथः ये तीर्थानि प्रचरन्तीति प्रचरन्तीति प्राचरन्ति सुकावन्त इति सुकावन्तः शङ्गिण इति निसङ्गिनः ये एतावन्तः च भुजागुंसः चाधिशः रुद्राः वितस्थिर इति वीतस्थिरे तेषां सहस्रयोजन इति सहस्रायोजने वेति धन्वानि धन्वसि नमः रुद्रेभ्यः ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषाम् अन्नं वातः वरुषं विषवः तेभ्यः दश प्राचीः दशा दक्षिणा दशा प्रतीचीः दशा उदीचीः दशा ऊर्ध्वाः तेभ्यः नमः ते नः मृगन्तो ते यं द्विष्महायः च नः द्वेष्टितं वहाजम्भे दधामि अश्वन्नो ऊर्जं पर्वते श्रियाणां वाते पर्जन्ये वरुणस्यासुष्मे अध्ययितोभ्यः ओषधीभ्यः वनस्पतिभ्यः इति वनस्पतिभ्यः अधीति संभृतामिति संभृतां तां नः इषम् ऊर्जं धत्तामृतः सकमृढाना इति संहृढाना अश्वन्नोते क्षुतो अमुं ते शुकोर्क्षतो यं विश्वः समुद्रस्य त्वा अवाकया अग्ने फरीति व्यामसि पावकः अस्मभ्यमित्यस्माभ्यं शिवः भवाहिमस्या त्वा आजराजुना अग्ने फरीति व्यामसि पावकः अस्मभ्यमित्यस्माभ्यं शिवः भवा उपाज्मन् उपेति वेतसे अवत्तरमित्यवतोत्तरं नदीषु आग्नेभित्तम् अपामुषि मण्डूकीताभिः एति गिहि सा इमं नः यज्ञं पावकवर्णमिति पावकावर्णो शिवं कृति
पावके एति चितयञ्च कृपाक्षावन्नो रुजे वृषसः ना भानुना तूर्वन्नो ना यावन्नो एतसश्च नूरणे एति यः घृणेनाथ तृषाणः अजरः अग्ने पावकारोतिषा मन्द्रजा देवा जिह्वजा एति देवान् वक्षि यक्षि चासाः नः पावका दिवः अग्ने देवान् यः एति वः उपेति हिड्नं हविः च नः अपामिदम् एनमिति नि अयनं समुद्रस्य निवेशनमिति निवेशनम् अन्यं ते अस्मदोत्पन्तो हेतजः पावकः अस्मभ्यमित्यस्माभ्यं शिवः भवा नमः ते हरसे शोचिषे नमः ते अस्तु अर्चिषे अन्यं ते अस्मदोत्पन्तो हेतजः पावकः अस्मभ्यमित्यस्माभ्यं शिवः भवानुषदैति नोषधे वटो अप्सुषैत्यप्सुषधे वटो वनसदैति वनासदे वटो बर्हिषदैति बर्हिषदे वटो सोवर्वैदैति सुवहाविदे वटो ये देवाः देवानां यज्ञाः यज्ञानां संवत्सरेणमिति संवत्सरेणमु उपेति भागम् आसदे अहुतादैत्य हुता अदः हविषः यज्ञे अस्मिन् स्वयं जोध्वम् धनः कृतस्य ये देवाः देवेषु अधीति देवत्वमिति देवा त्वम् अयन्नो ये ब्रह्मणः पुर एतारिति पुरा एतारः अस्या येभ्यः नारुते वपते धामा किं च न ते दिवः न पृथिव्या अधीति स्नुषु प्राणदागिति प्राण ुर्दागिति चक्षुहोदाः वर्चोदागिति वर्चहादाः परिबोधागिति परिवहादाः अन्यं ते अस्मदोत्पन्तो हेतजः पावकः अस्मभ्यमित्यस्माभ्यो शिवः भवाग्निः दिग्वेदाशोचिषः एकंसुतो विश्वं नीति अत्रिणम् अग्निः नापुंसते रयं सह एनानेकेना सुविदत्रगिति सोविदत्रः अस्मैति इष्टा देवानागजिष्ठगिच्चागजिष्टावस्ति दब्धः गोपागिति गोपाः उता नः परस्मादिति परहापाः अग्नेः द्योमदिति द्योमतो उता रेवतो दितिः यः इमा विश्वा भुवनानि जुह्मतो ऋषिः होता निषसादेति निषसादेति निषसादा पिता नः सः आशिषेत्याशिषा द्रविणम् इच्छमानः परमच्छदैति परमाच्छदः वरे एति विवेशा विश्वकर्मेति विश्वाकर्मा मनसा गतो विहाजागिति विहायाः धाता धातेति विधाता परमा उता सन्दृगिति सन्दृगो निष्ठानि समिति ईशा मतन्ति यत्रा सप्तर्षीरिति सप्तार्षीण परः एकम् आहुः यः नः पिता जनिता यः धातेति विधाता यः नः सतः अभि एति सतो जाना यः देवानां नामधागिति नामाधाः एकः एवातम् संप्रश्नमिति संप्रश्नं भुवनाहिन्ति अन्या भुवनागन्याधे एति इदन्ता द्रविणं समिति अस्मै ऋषयः पूर्वे झरितारः न भूना असूर्ता असूर्ता रजसा विमान इति विमाने ये भूतानि समकुण्वन्ति सम्मकुण्वन् विमानि नातं तथा यः इदं जाना अन्यतो युष्माकं मन्तरं भवाति निहारेण पावृता जल्प्या च असुद्रूपायित्य सोद्रूपः थशासयित्युक्थाशासः चरन्ते परः दिवा परः येना पृथिव्याः परः देवेभिः असुरैः गुहा आगतोकाम् स्वितो गर्भं प्रथमं त्रे आपः यत्रा देवाः समगच्छन्तेति समगच्छन्ता विश्वे एतम् इतो गर्भं प्रथमं त्रे आपः यत्रा देवाः समगच्छन्तेति समगच्छन्ता विश्वे अजस्यानाभौ अधीति एकम् अर्पितं यस्मिन्नो इदं विश्वं भुवनम् अधीति श्रुतं विश्वकर्मेति विश्वाकर्मा आहि अजनिष्टा देवः आद इतो गन्धर्वः भवतो द्वितीयः तृतीयः पिता जनिता ओषधीनाम् अपाङ्गर्भं द्वितीय दधातो पुरुत्रेति पुरुत्रा चक्षुषः पिता मनसा हि धीरः कृतं इति जन्तु अन्नमाने इति यदा इतो अन्ताः तदृकुमहन्ता पूर्वे आत् इतो जावा पृथिवी इति जावा यावा पृथिवी इत्यावा पृथिवी प्रथेतां विस्फुतश्चक्षुर्ते विस्फुतः चक्षुः उता विस्फुतो मुखः इति विस्फुतः मुखः विस्फुतो हस्त इति विस्फुतः हस्तः उता विस्फुतस्पादिति विस्फुतः पातो समिति बाहोभ्यामिति बाहोभ्यां नमति समिति तत्रैः द्यावा पृथिवी इत्यावा पृथिवी जनयन्नो देवः एकः किं स्वितो आसीतो अधिष्ठानमित्युथे स्थानम् आरम्भणमित्यारम्भणम् तामतो स्वितो किम् आसीतो यदि भूमिं जनयन्नो विश्वकर्मेति विश्वाकर्मा आवीति जाम्
विश्वचक्षायति विश्वाचक्षाहाक्यं श्रुतो वनं कः ऊषः वृक्षः आसेतुवगतः यावा पृथिवे द्यावा पृथिवे निष्ठतक्षुर्तिनितक्षुः मनीषिणः मनसा पृच्छता अयतु ऊततु यतो अधिष्ठदित्यधि अधिष्ठतो भुवनानि धारयन्नो याथे धामानि परमानि यावमाया मध्यमा विश्वकर्मन्नति विश्वाकर्मण्णोतायमा शिक्षा सखिद्भैरसखेभ्यः विषि धावयति स्वधावहाभयं शस्वातनवं दुषानः वाचः पुतं विश्वमानमिति विश्वाकर्माणम् ऊतये मनोविदविदमहायुधं वाजे अद्याहुवे वासः नहानेतिष्ठा अवनानि दोषदे विश्वशम्भोरिति विश्वाशम्भोः अवसे साधुकर्मेति साधुकर्म विश्वकर्मन्नति विश्वाकर्मणो हविषा वावृधानः स्वजं शस्वातनवं दुषानः मुह्यन्तो अन्ये अभितः सपुत्राः यः अस्माकं मघवेति मघाभासूरिः अस्तो विश्वकर्मन्नति विश्वाकर्मणो हविषा वृधनेन प्रातारम् इन्द्रं न कृणोः अवध्यं तस्मै विषः समिति अनमन्ता पूर्वीः अयम् उग्रः विहव्य इति विहव्यः यथा आसदो समुद्राय वजुनाया सिन्धूनां पतजे नमः नदीनां सर्वासां पित्रे जुहुता विश्वकर्मणेति विश्वाकर्मणे विश्वा अमर्चं हविः उदिति एनं तरामिति दोतरां हजा अग्ने घृतेन आहुतेत्या आहुता राजः पोषेनासमिति शुचा प्रचेति प्राचजा चाधनेन च इन्द्रायमो मृतरामिति प्राथरां कृतिर्जातानां जातानां वसतो वशी समिति एनं वट्टसा सुजा देवेभ्यः भागधा इति भागाधाः सतो यस्या कुर्मः हविः गृहेताम् अग्ने वर्धया त्वं तस्मै देवाधीति ब्रुवन्नो अयं च ब्रह्मणः प्रतिः उदिति ऊत्वः विश्वे देवाः अग्ने भरन्तोषित्तिभिर्दिशत्तिभिः सह नः भवाशवतमगिति शुभातमः सुप्रतीकेति सुप्रतीकः विभावसरति विभावसुः पञ्चादिशा देवीः यज्ञं नवन्तो देवीः अवेति अमजम् दुर्मतिमिति दुहोमतं बाधमानाः राजः पोषे यज्ञपतिमिति यज्ञाभृतं आभजन्तेरिच्च आभजन्तेः राजः पोषे अधीति यज्ञः स्थातो समिद्धगिति संविद्धे अग्नौ अधीति मामहानः उक्थपत्रयुक्थापुत्रः ईड्यः गभीतः दत्तां घर्मम् ऋष्येति परिऋष्या यजन्ता ऊर्जागतो षट्णं शमन्ता देवाः दैव्याया सत्रे जोष्ट्रे देवस्येति देवाश्रीः श्रीमना इति श्रीफणाः शतपजा इति शतापजाः हरिऋष्येति परिऋष्या देवाः यज्ञम् आजन्नो सूर्यस्मृति सूर्यारश्मिः हरिकेशैत हरिकेशः पुरस्तातो सुविता ज्योतिः उदिति यानो अजस्रं तस्या पूषा प्रसवति प्रासवं याति देवः सम्पश्यन्ति सम्पश्यन्नो विश्वा भुवनानि गोपा इति गोपाः देवाः देवेभ्यः ध्वर्यन्तः स्थोभेतं सुमित्रे सुमिता गिदध्यै तुरीयः यज्ञः यत्र हव्यं येति ततः पावकाः आसित इत्यासितः नः दुषन्तां विमान इति विमानः एषः दिवः मध्ये अस्ते इति अन्तरिक्षं सः विश्वासीः अभीति
आदद्धारुत समर्सजो विकानी स्वामर्नावान् वद्वदाना रान्माः मान्तावी द्रपर्वतं वियार्ध्वः श्रेजाद्धा राह आवायद्दान वान् हान् ओ ये डा ये खयन्ति आपा स्यो वा आयन्द्रञ्जातम् कोपा आसाताय वन्वाना सा सुवीर्या आहुवा वृधे न किदेवाः इनाय इनीमासाय मासीया न कियायो पाया पयामासाय मासीया मन्द्रस्तुत्याम् चारा चरामासाय मासीया दोषो आघात बृहद्गाया दुमद्गामान् आथर्वाना स्तुहि औ ये देवा सवो वा ता येषो वृषाः आपूर्व्याः योच्छति होवा ये प्रियादाये वा स्तोषा वामा स्विनो वा ब्रूहायि पूर्णाहुतिमुत्तमाम् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति यथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा